एतदाज्ञाय तत्सर्वं हनुमान् मारुतात्मजः भूयश्चमुपचक्राम वचनं वक्तुमुत्तरं सबलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः शीलमासाद्य सीताया ममच्च प्रवणं मनः तपसा धारयेल्लोकान् क्रुद्धो वा निर्दहेदभिः सर्वदाधिप्रवर्तोऽसौ रावणो राक्षसादिभः तस्य तां संहृसतो गात्रं तपसा न विनाशितं न तत्नीशिककुर्यात् सम्पृष्टा पाणिना सती जनकस्यात्मजा कुर्यात् यत्क्रोध कलुषीकृता जाम्बवत्प्रमुखान् सर्वान् अनुज्ञाप्य महाहरीन् अस्मिन्नेवं कदे कार्ये भवतां च निवेदिते न्याय्यं स्म सह वैदेह्या दृष्टुं तौ पार्थिवात्मजौ अहमेकोऽभिप्राप्य पर्याप्तसराक्षगणां पुरीं तां लङ्कां तरसां हन्तुं रावणं च महाबलं किं पुनः सहितो वीरैर्बलवद्भिः कृतात्मभिः कृतास्त्रैर्प्लवगैः शूरैर्भवद्भिर्विजयैक्षिभिः अहं तु रावणं युद्धे ससैन्यं शूरशरम् सह पुत्रं वदिष्यामि सहोदरयुतं युति ब्राह्ममैत्रं च रौद्रं च वायव्यं वारुणं तथा यदि सक्रजितोऽस्त्राणि दुर्निरीक्ष्यानि संयुगे धान्यहं विदमिष्यामि निहनिष्यामि राक्षसान्।